श्री प्रारम्भः ॐ अन्नपूर्णायै नमः ॐ शिवायै नमः ॐ देव्यै नमः ॐ भीमायै नमः ॐ पुष्ट्यै नमः ॐ सरस्वत्यै नमः ॐ सर्वज्ञायै नमः ॐ पार्वत्यै नमः ॐ दुर्गायै नमः ॐ शर्वाण्यै नमः ॐ शिवल्लभाय नमः ॐ वेदवेद्याय नमः ॐ महाविद्याय नमः ॐ विद्यादात्र्यै नमः ॐ विशारदायै नमः ॐ कुमार्यै नमः ॐ त्रिपुरायै नमः बालायै नमः ॐ लक्ष्म्यै नमः ॐ श्रिै नमः ॐ ॐ भवान्यै नमः ॐ विष्णुजनन्यै नमः ॐ ब्रह्मादिजनन्यै नमः ॐ गणेशजनन्यै नमः ॐ शक्त्यै नमः ॐ कुमारजनन्यै नमः ॐ शुभायै नमः ॐ भोगप्रदायै नमः ॐ भगवत्यै नमः ॐ भक्ताभीष्टप्रदायिन्यै नमः ॐ भवरोगहरायै नमः ॐ भव्यायै नमः ॐ शुभ्रायै नमः ॐ परममङ्गलायै नमः ॐ भवान्यै नमः ॐ चञ्चलायै नमः ॐ गौर्यै नमः ॐ चारुचन्द्रकलाधराय नमः ॐ नमः ॐ विश्वमात्रे नमः ॐ विश्ववन्द्यायै नमः ॐ विलासिन्यै नमः ॐ आर्याय नमः ॐ कल्याणनिलयाय नमः ॐ रुद्रान्ये नमः ॐ कमलासनायै नमः ॐ शुभप्रदायै नमः ॐ शुभायै नमः ॐ अनन्तायै नमः ॐ वृत्तपीनपयोधरायै नमः ॐ अम्बायै नमः ॐ संहारमथन्यै नमः ॐ मृडान्यै नमः ॐ सर्वमङ्गलायै नमः ॐ विष्णुसंसेविताय नमः ॐ सिद्धायै नमः ॐ ्रह्मण्यै नमः ॐ सुरसेवितायै नमः ॐ परमानन्ददायै नमः ॐ शान्त्यै नमः ॐ परमानन्दरूपिण्यै नमः ॐ परमानन्दजनन्यै नमः ॐ परायै नमः ॐ आनन्दप्रदायिन्यै नमः ॐ परोपकारनिरतायै नमः ॐ परमायै नमः ॐ भक्तवत्सलायै नमः ॐ पूर्णचन्द्राभवदनायै नमः ॐ पूर्णचन्द्रनिभांशुकायै नमः ॐ शुभलक्षणसम्पन्नायै नमः ॐ शुभानन्दगुणार्णवायै नमः ॐ शुभसौभाग्यनिलयायै नमः ॐ शुभदायै नमः ॐ रतिप्रियायै नमः ॐ चण्डिकायै नमः ॐ चण्डमथन्यै नमः ॐ चण्डदर्पनिवारिण्यै नमः ॐ मार्ताण्डनयनाय नमः ॐ साध्यै नमः ॐ चन्द्राग्निनयनायै नमः ॐ सत्यै नमः ॐ पुण्डरीकहरायै नमः ॐ पूर्णाय नमः ॐ पुण्यदायै नमः ॐ पुण्यरूपिण्यै नमः ॐ मायातीतायै नमः ॐ श्रेष्ठमायायै नमः ॐ श्रेष्ठधर्मात्मवन्दितायै नमः ॐ असृष्ट्यै नमः ॐ सङ्गरहितायै नमः ॐ सृष्टिहेतवे नमः ॐ कपर्दिन्यै नमः ॐ वृषारूढायै नमः ॐ शूलहस्तायै नमः ॐ स्थितिसंहारकारिण्यै नमः ॐ मन्दस्मिताय नमः ॐ स्कन्दमात्रे नमः ॐ शुद्धचित्तायै नमः ॐ मुनिस्तुतायै नमः ॐ महाभगवत्यै नमः ॐ दक्षायै नमः ॐ दक्षाध्वरविनाशिन्यै नमः ॐ सर्वार्धदात्र्यं नमः ॐ सदाशिवकुटुम्बिन्यै नमः ॐ नित्यसुन्दरसर्वाङ्ग्यै नमः ॐ सच्चिदानन्दलक्षणायै नमः इति सम्पूर्णम्